सदा सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशक 51 51 अघासुर वध वर्णनम्। कदाचन व्रजशिशुभिः समं भवान् वनाशने विहितमतिः प्रगेतराम् समावृतो बहुतरवत्समण्डलैः सते मनैर्निरगमदीशजेमनैः विनिर्यतस्तव चरणाम्बुजद्वयात् उदञ्चितं त्रिभुवनपावनं रजः महर्षयः पुलकधरैः कलेबरैः उदूहिरे धृतभवदीक्षणोत्सवाः प्रचारयत्यविरलशाद्वले तले पशून् विभो भवति समं कुमारकैः अघासुरोऽन्यरुणदघाय वर्तनीं भयानकः सपदि शयानकाकृतिः महाचल प्रतिमतनोर्गुहानिभ प्रसारित प्रथितमुखस्य कानने मुखोदरं विहरण कौतुकाद्गताः कुमारकाः किमपि विदूरगे त्वयि प्रमादतः प्रविशति पन्नगोदरं क्वथत्तनौ पशुपकुले सवात्सके विदन्निदं त्वमपि विवेशितः प्रभो सुहृज्जनं विशरणमाशु रक्षितुम् गलोदरे विपुलितवर्ष्मणा त्वया महोरगे लुठति निरुद्धमारुते द्रुतं भवान् विदलितकण्ठमण्डलो विमोचयन् पशून् विनिर्ययौ क्षणं दिवि त्वदुपगमार्थमास्थितं महासुर प्रभवमहो महो महत् विनिर्गते त्वयि तु निलीनमञ्जसा नभस्थले न ऋतुरथो जगुःसुराः सविस्मयैः कमलभवादिभिः सुरैः अनुद्रुतस्तदनुगतः कुमारकैः दिने पुनस्तरुणदशामुपेयुषि स्वकैर्भवानतनुत भोजनोत्सवम् विषाणिकामपि मुरलीं नितम्बके निवेशयन् कवलधरः कराम्बुजे प्रहासयन् कलवचनैः कुमारकान् बुभोजितः 13 गणैर्मुदानुतः सुखाशनन्त्विह तव गोपमण्डले मखाशनात् प्रियमिव देवमण्डले इति स्तुतस्त्रिदश वरैर्जगत्पते मरुत्पुरी निलय गदात् प्रपाहि माम् नारायण अखिलगुरो भगवन्नमस्ते।